वन्दे उत्कलजननी, वन्दे उत्कलजननी, वन्दे उत्कलजननी, वन्दे उत्कलजननी। घन घन वन गिरिराजितङ्गी, नीलभूधरमाला साजितरङ्गे, कलकल मुखरित चारु विहङ्गे, जननी जननी जननी, वन्दे उत्कलजननी, वन्दे उत्कलजननी, वन्दे उत्कलजननी। इत्यत्र अहम् उत्कलदिवस उपलक्ष्ये एवं उत्कलं जननीति मत्वा अहं सर्वेषां जनानां कृते उत्कलदिवसस्य हार्दार अभिनन्दयामि। एवं मम हृदयान्तक्रटुरि यत् एते अभिवादनम् अस्ति सर्वेषाम् उत्कलजनानां कृते एवम् उत्कलवहिजनानां कृते इत्यत्र अहम् अभिवादयामि उत्कलदिवसस्य। वन्दे उत्कलजननी, वन्दे उत्कलजननी, वन्दे उत्कलजननी। जयतु संस्कृतं, जयतु भारतं, जय जगन्नाथं। वन्दे।